नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् स्वीकृतः 18 श्लोकः अहमत्र पठामि। अन्धबन्ध इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। अथ श्लोकस्य अस्य पदच्छेदः। अन्धबन्धः इमे देहाः नित्यस्य उक्ताः शरीरिणः अनाशिनः अप्रमेयस्य तस्माद् युध्यस्व भारत। अतः श्लोकस्य अस्य अन्वयः। हे भारत, नित्यस्य अनाशिनः अप्रमेयस्य शरीरिणः इमे देहाः अन्धबन्धः उक्ताः तस्माद् युध्यस्व। अनन्तरं श्लोकस्य अस्य सारांशः। नित्यस्य शाश्वतस्य नाशरहितस्य ज्ञातुमशक्यस्य शरीरे वर्तमानः आत्मनः इमे देहाः नाशसहिताः भवन्ति इति कथ्यन्ते। अतः भो अर्जुन, त्वं युद्धं कुरु। एषः एव श्लोकस्य अस्य सारांशः। धन्यवादः।